ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಸ್ಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ ಯುಷ್ಮಾಕಂ ಪುರತಃ. ಗಾವೋ ಮಮಾಗ್ರತಃ ಸಂತು ಗಾವೋ ಮೇ ಸಂತು ಪೃಷ್ಠತಃ ಗಾವೋ ಮೇ ಹೃದಯೇ ನಿತ್ಯಂ ಗವಾಂ ಮಧ್ಯೆ ವಸಾಮ್ಯಹಂ. ಅಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಪದಚ್ಛೇದಂ ಜಾನೀಮಃ. ಗಾವಃ ಮಮ ಅಗ್ರತಃ ಸಂತು ಗಾವಃ ಮೇ ಸಂತು ಪೃಷ್ಠತಃ ಗಾವಃ ಮೇ ಹೃದಯೇ ನಿತ್ಯಂ ಗವಾಂ ಮಧ್ಯೆ ವಸಾಮಿ ಅಹಂ. ಅನ್ವಯಾನುಗುಣಂ ವಯಂ ಇದಾನಿಂ ಪದಾನಾಂ ಯೋಜನಂ ಜಾನೀಮಃ. ಗಾವಃ ಮಮ ಅಗ್ರತಃ ಸಂತು ಗಾವಃ ಮೇ ಪೃಷ್ಠತಃ ಸಂತು ಗಾವಃ ಮೇ ಹೃದಯೇ ನಿತ್ಯಂ ಸಂತು ಇತಿ ಸ್ವೀಕರ್ತವ್ಯಂ. ಗವಾಂ ಮಧ್ಯೆ ಅಹಂ ವಸಾಮಿ. ಅತ್ರ ಗೋಮಾತುಃ ಪ್ರಾರ್ಥನಾ अस्ति. पूर्वमपि मया गवां विषये श्लोकाः पाठिताः. अत्रापि युष्माकं पुरतः अन्यः एकः श्लोकः विद्यते. गोमातुः प्रार्थना अत्र विद्यते. अत्यन्तश्रेष्ठतमा देवी वर्तते गौः. वयं सर्वे गोमातुः क्षीरं पीत्वा एव जीवनं कुर्मः. सा गोमाता जलाशयात् अशुद्धं वा शुद्धं वा भवतु तादृशं जलं पीत्वा शुष्कानि तृणानि खादित्वा अमृततुल्यं दुग्धं यच्छति सर्वेभ्यः. अतः सा अस्माकं सर्वेषां माता अस्ति. जगन्माता एव सा अस्ति. अतः तादृशी पवित्रा देवी गोमाता मम अग्रतः भवतु. सर्वाः अपि गावः मम अग्रतः तिष्ठन्तु, अहं पूजां करोमि. एवमेव गावः धेनवः मम पृष्ठतः अपि भवन्तु. मम हृदयेऽपि नित्यं गवां विषये भक्तिभावना भवतु. अहं सदापि गवां मध्ये वासं कर्तुम् इच्छामि. परमपवित्रं स्थानं भवति गोस्थानं. यत्र गावः भवन्ति तादृशं स्थानम् अत्यन्तश्रेष्ठतमं स्थानं भवति. गवि सर्वाः अपि देवताः निवसन्ति. सर्वाः अपि शक्तयः गवि एव भवन्ति. अतः तादृश्यः गावः मां परितः सदापि भवन्तु, अन्तः अपि भवन्तु इति भक्तिभावनया एषः श्लोकः पठ्यते. अयं श्लोकः अनुष्टुप् छन्दसि विद्यते. एकवारं गायाम. गावो ममाग्रतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदये नित्यं गवां मध्ये वसाम्यहम्. एतादृशं श्लोकं स्वीकृत्य पुनः आगमिष्यामि. तावत्पर्यन्तं भवन्तः एनं श्लोकं पठित्वा अभ्यासं कुर्वन्तु, कण्ठपाठं च कुर्वन्तु. धन्यवादः. शुभमस्तु.